प्रिय भक्तों, आज यह वीडियो आपको प्राप्त हुआ है तो आप बेहद भाग्यशाली हैं। इस महत्वपूर्ण वीडियो के माध्यम से सूर्यपुत्र शनिदेव भगवान का जो प्रभावशाली मंत्र हम आपको बताने जा रहे हैं, आज तक जिस मनुष्य ने भी इस मंत्र का श्रवण 51 या 108 बार किया है, उसको अपने जीवन में अपनी इच्छा अनुसार फल प्राप्त हुआ है। चाहे फिर वह गाड़ी हो, घर हो, पैसा हो, धन हो, दौलत हो, शनिदेव की कृपा सदैव उस मनुष्य के ऊपर बनी रही है। भक्तों, यह मंत्र बेहद प्रभावशाली मंत्र है और बेहद चमत्कारी मंत्र है। शनिदेव के इस मंत्र के प्रभाव से आपके घर में पैसों का ऐसा भंडार लगेगा कि जीवन भर समाप्त नहीं होगा। कितना भी बड़ा संकट हो, कितनी भी बड़ी समस्या हो, शनिदेव भगवान की कृपा से वह इस मंत्र के प्रभाव से जल्द उसका समाधान हो जाएगा। भक्तों, एक कहावत वर्षों से चली आ रही है, शनिदेव की महिमा राजा को रंक और रंक को राजा बना देती है। भक्तों, सारा संसार जानता है शनिदेव भगवान न्याय के देवता हैं और न्याय के देवता शनिदेव जिस भी मनुष्य के साथ अन्याय होता देखते हैं, उसके साथ न्याय यह स्वयं करते हैं। भक्तों, इस प्रभावशाली मंत्र के प्रभाव से आपकी संतान पर कभी कोई कष्ट नहीं आएगा, कोई संकट नहीं आएगा। उनके सभी संकट दुख शनिदेव भगवान हर लेंगे। तो चलिए प्रिय भक्तों, आपको बताते हैं यह दिव्य मंत्र। लेकिन इसको बताने से पहले, हे शनिदेव भगवान, आज जो मेरे YouTube channel को सब्सक्राइब करें, वीडियो को एक दिल से लाइक करें, आप उनकी संतान की उम्र लंबी कर देना और उनके घर में धन दौलत की कमी कभी मत रहने देना। तो प्रिय भक्त, मेरे YouTube channel को सब्सक्राइब करके वीडियो को एक दिल से लाइक कर दें और कमेंट में जय शनिदेव भगवान अवश्य लिख दें, ताकि आपकी हाजिरी सूर्यपुत्र शनिदेव भगवान के चरणों में लग जाए। भक्तों, मंत्र कुछ इस प्रकार है। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्।